इति श्रीनृसिंहपञ्चामृतस्तोत्रम् अहो बिलं नारसिंहं गत्वा रामप्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तोषीत्खमलापतिम् अहो बिलं नारसिंहं गत्वा रामप्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु कमलापतिम् गोविन्दकेशव जनार्दनवासुदेव विश्वेशविश्वमधुसूदनविश्वरूपा श्रीपद्मनाभपुरुषोत्तमपुष्कराक्ष नारायणाच्युतनृसिंह नमो नमस्ते देवासमस्ता कलियोगिमुख्याः गंदर्व विद्याधर किन्नराश्च यत्पादमूलं सतत नमन्ति तम नार सिंह शरण गि वेदान समस्तान कलुशास्त्र गर्भान विद्या यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोस्मि ब्रह्मा शिवस्त्वं

पञ्चामृतमनुत्तमम् पटन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः राघवेन कृतं स्तोत्रं पञ्चामृतमनुत्तमम् पठन्ति ये द्विजवराः तेषां स्वर्गस्तु शाश्वतः इति श्रीनृसिंहपञ्चामृतस्तोत्रम् समाप्तम्